महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। तो भारतम जयतु संस्कृतम एपी संस्कृत स्टडीज यूट्यूब चैनल को समस्त को स्वागतम। श्रद्धेय छात्र छात्री माने आज आम मैंने युक्त 2 द्वितीय वर्ष एमएल संस्कृत गद्यभागस्थ सुश्रुत से जंत्रशस्त्र कर्माणी प्रश्नोत्तर आलोचना करिबा। कारण पूर्व अध्याय मानकरे यार विशद आलोचना सरीची। आज एही विषय क्यों प्रकार प्रश्न आमर परीक्षा आसीबो सेही परीक्षा उपयोगी किछि प्रश्न आलोचना करिबा। प्रथमे एथिरो आमे पाइबा निर्वाचन धर्मी प्रश्नोत्तराणी जाहाको कहउछि मल्टीपल चॉइस क्वेश्चंस। तादरे अनेक क्वेश्चंस आसी परिबो, तंगरी आमे सेति पई विषय को टेक्निक भाबरे रीडिंग पढिले ही आमे ही मल्टीपल चॉइस क्वेश्चंस गुडी को करिबा को हमको सहज व सरल हेबो। तथापि किछि क्वेश्चन आलोचना करिबा। चिकित्सा विज्ञाने डैश भेषज चिकित्सा शस्त्र चिकित्सा च इति त्रयोः विभागाः दो विभागौ चत्वारः विभागा। चिकित्सा विज्ञाने दो विभागौ। आयुर्वेदे दो डैश प्रचलितौ संप्रदाय विभागौ पंथानौ। उत्तर हेव संप्रदाय। चरक संहिता सुश्रुत संहिता च प्रसिद्धौ डैश हर्ष ग्रंथौ नाट्य ग्रंथौ आर्ष ग्रंथौ। उत्तर हेव आर्ष ग्रंथौ। वाल्मीकि रामायणे डैश उल्लेखः अस्ति धन्वन्तरे चरकस्य सुश्रुतस्य। उत्तर हेव सुश्रुतस्य। एठी क्वेश्चन ही परिबो पुनर्बार वाल्मीकि डैश सुश्रुतस्य उल्लेख अस्ति वाल्मीकि रामायणे। सेटारे चॉइस दिया जीव रामायणे महाभारते इत्यादि। सुश्रुतः डैश पुत्रः अत्रेः विश्वामित्रस्य वसिष्ठस्य। सुश्रुतः डैश पुत्र विश्वामित्रस्य। एटी क्वेश्चन को बुले की पचरा जाई पारे डैश विश्वामित्रस्य पुत्रः। जार आंसर सुश्रुत सेटी सुश्रुत चरक अन्य किछि नाम भी दिया जाई परिबो। तत्र डैश अपि न भवन्ति इति आधुनिक आक्षेपं कुर्वन्ति मूलानि कुलानि चित्राणि आंसर। आर्ष ग्रंथानां रचना तो डैश भवति सालंकाराः सूत्ररूपाः विविधा विचित्रा। उत्तर हेव सूत्ररूपा। सूत्रम गणितवत डैश भवति संक्षिप्तं विक्षिप्तं प्रक्षिप्तं। आंसर हव संक्षिप्तं। सूत्रस्य अवगमनार्थं डैश आवश्यकता भवति टीकायाः चित्रस्य व्याख्यानस्य। उत्तर हव व्याख्यानस्य। एतय पृष्ठभूमिकया यदि अवलोक्यते तर्हि डैश आधुनिकै वैज्ञानिकै अपि श्लाघनीय भवति। डल्हण टीका सुश्रुत ग्रंथ चरक ग्रंथ सुश्रुत ग्रंथ उत्तर। वस्तुतः शस्त्रकर्मणि डैश हस्त एव प्रधानतमः रुग्णस्य वैद्यस्य जनस्य। उत्तर हेव वैद्यस्य। तत्र डैश स्वस्तिक यंत्राणि 20 25 24। उत्तर हेव 24। तानि सर्वाणि प्रायः तत्सदृश वस्तु निर्मितानि वा लौह निर्मितानि रौप्य निर्मितानि सुवर्ण निर्मितानि। उत्तर हेव लौह निर्मितानि। तत्र स्वस्तिक यंत्राणि डैश भवेयुः दशांगुल प्रमाणानि अष्टादशांगुल प्रमाणानि अष्टांगुल प्रमाणानि। उत्तर हेव अष्टादश अंगुल प्रमाणानि। एवं सुश्रुत विवरणम् अतीव डैश अस्ति अर्थगर्भितं सारगर्भितं भावगर्भितं। उत्तर हेव अर्थगर्भितं। तेन एव शल्योद्धरणं डैश भवति दुष्करं पुष्करं सुकरम्। उत्तर हेव सुकरम्। एतदर्थं सुश्रुतेन डैश आविष्कृता काय चिकित्सा सुनम्य शस्त्रचिकित्सा शल्य चिकित्सा। उत्तर हेव सुनम्य शस्त्रचिकित्सा। तस्यां स्थापनार्थं स्थापनार्थं नितरं डैश अपेक्षितं भवति कौशलं मुशलं शस्त्रम्। उत्तर हेव कौशलं। सुनम्य शस्त्रचिकित्सायां प्राचीन भारतीयाः अतीव डैश आसन् कुशलाः परिणताः निपुणा। समानार्थक शब्द तीनोटी अछि। उत्तर हेव वही अनुसारे परिणताः। भारते डैश तमे ख्रीष्टाब्दे एव देशीय वैद्याः एतत् प्रकल्पं कुर्वन्ति स्म। 1937 1839 1737। उत्तर हेव 1737। ई भଳି आउरी किछि प्रश्न भी या भितरु ही परिबो जेपरि कि हमर डैश शलाकाः सन्ति 28 शलाकाः सन्ति। डैश उपयंत्राणि सन्ति 25 उपयंत्राणि सन्ति।
वैद्यस्य डैश एव प्रधानतमः वैद्यस्य हस्त एव प्रधानतमः सुश्रुतः डैश संवत्सरेभ्यः पूर्वम् आसीत् इति वक्तुं शक्यते 5000 6000 7000 6000 संवत्सरेभ्यः पूर्वम् अष्टांग आयुर्वेदस्य शल्य डैश एष ग्रन्थः शल्यकर्म प्रधान एष ग्रन्थः आधुनिक ग्रंथेषु विषय प्रतिपादनं डैश सुस्पष्टं च भवति सुनिश्चितं सुस्पष्टं च भवति एइभଳି किछि अनेक किछि प्रश्न ही परिबो जेभଳି भाबरे आउरी किछि अछि अस्माभि एतत् अवश्यं स्मर्तव्यं यत् एतानि डैश तदानीन्तन काले शल्यकर्मणि उपयुक्तानि आसन् उत्तर एव यन्त्राणि विंशति विधानि डैश सुश्रुतेन उक्तानि सन्ति एहरे हव विंशति विधानि शस्त्राणि तापरे पुनः नासिकाय स्वरूपस्य परिवर्तनं नाम डैश पुनर्नासांग रचना अंगानाम् अस्थिनां च शरीरात् अपसारणं नाम डैश अंगास्थि विच्छेदनं शरीरे जातानां रोगग्रंथिनां निवारणं नाम डैश गुणमोन्मूलनम् एभଳି भाବରେ ମଧ୍ୟ क्वेश्चन ही परिबो तापरे हम जिबा एक पदेन प्रश्नोत्तराणि प्रायतः जो गुड़िक मल्टीपल चॉइस क्वेश्चन एवं निर्वाचन धर्मी प्रश्नोत्तर आलोचना हुए से मध्यरु किछि भी प्रश्न हमर एक पद उत्तर रे आसी परिबो तथापि हम किछि सैंपल क्वेश्चन रा डिस्कशन करिनवा सुश्रुतस्य यंत्रशास्त्र कर्माणि इति प्रबंधस्य कः रचयिता एन ईश्वरन के एच कृष्णमूर्ति रमाकांत शुक्ला उत्तर है के एच कृष्णमूर्ति आयुर्वेदे कतिपय संप्रदाय प्रचलितो दो शौर्यं किं निर्भयत्वम् आशुक्रियया आतुरस्य चिरं किं न भवति क्लमः आर्षग्रन्थानां रचना किं भूता भवति सूत्ररूपा सूत्रं गणितवत् किं भवति संक्षिप्तं सूत्रस्य अवगमनार्थं कस्य आवश्यकता भवति व्याख्यानस्य को ग्रन्थः आधुनिके वैज्ञानिके श्लाघनीय भवति सुश्रुत ग्रन्थः सुश्रुतः कस्य पुत्रः विश्वामित्रः विश्वामित्रस्य पितुः नाम किं सुश्रुतः सुश्रुतोक्तानां शस्त्रकर्मणि उपयुज्यमानानां यन्त्राणां संख्या कति अस्ति शताधिका अस्ति यन्त्राणि कति प्रकारकाणि 5 6 चतुः उत्तर एव 6 प्रकारकाणि वस्तुतः शस्त्रकर्मणि कः एव प्रधानतमः हस्तः वैद्यस्य हस्तः सुश्रुतः कतिभ्यः संवत्सरेभ्यः पूर्वम् आसीत् इति वक्तुं शक्यते 6000 6000 सुश्रुत विवरणम् अतीव किंभूतम् अस्ति अर्थगर्भितं तेन एव किं सुकरं भवति शल्योद्धरणं कति उपयन्त्राणि 25 एभଳି क्वेश्चन ही परिबो कति शलाकाः 28 कति उपयन्त्राणि 25 कति स्वस्तिक यन्त्राणि सन्ति 24 कति विधानि शस्त्राणि सुश्रुतेन उक्तानि 20 विधानि सुश्रुतस्य का तदीय नासा प्रतिष्ठापन कार्यनिमित्तिका अस्ति सुश्रुतस्य का सुश्रुतस्य अद्यतन ख्यातिः अस्ति लग्नस्य शल्यस्य किमर्थं स्वस्तिक यन्त्राणि उपयुज्यन्ते उद्धरणार्थं सुश्रुतेन कीदृशी चिकित्सा आविष्कृता सुनम्य शस्त्रचिकित्सा का सुनम्य शस्त्रचिकित्साया जननी भारत भूमि तदनन्तरं यूरोप देशेषु फाळपट्टळ विधान विषये किं जातः महान् प्रचारः यन्त्रकर्म शस्त्रकर्मसु सुश्रुतस्य किं नूनं गवेषणा सापेक्षं तस्य अवदानम् एभଳି और अनेक प्रश्न आसी परिबो जेपरि कि कस्यं पत्रिकायां कस्यं नामिकायां पत्रिकायां फाळपट्टळ विधानस्य चित्रं प्रकटितमासीत् जेंटलमेन्स मैगजीन नासिकाय स्वरूपस्य परिवर्तनं नाम किं पुनर्नासांग रचना अंगानाम् अस्थिनां च शरीरात् अपसारणं नाम किं अंगास्थि विच्छेदनं शरीरे जातानां रोगग्रन्थीनां निवारणं नाम किं गुणमोन्मूलनम् कंठस्य अधस्थ स्थितेषु भागेषु उत्पन्नानां व्रणादीनां चिकित्सा नाम किं शल्यतन्त्रम् यन्त्राणि
प्रायतः केन निर्मितानि लौहेन निर्मितानि तत्सदृश वस्तु निर्मितानि वा के कानि अष्टादश अंगुल प्रमाणानि भवेयुः स्वस्तिक यंत्राणि सुश्रुत विवरणम् अतीव कीदृशम् अस्ति अर्थगर्भितम् अस्ति एभଳି କିଛି प्रश्न एक पद उत्तर रे आसी परिबो तापरे संक्षिप्त प्रश्नोत्तर अछि जदि च एही विषयटी टिके अन्य विषय तुलना रे कष्टकर अटे तथापि एठारे हमकु मनोर किछि लेखा जाई पारे आमे माने मनोर किछि लेखि परिबा संभव नै तन करी ए विषय को हमें यथा संभव अधिक रु अधिक यदि हमें रीडिंग पढिबा ताहले आमे 2 मार्क या 3 मार्क जो 2 प्रकार क्वेश्चन आसुची उत्तर लिखिया पई 2 बा 3 बा 4 टी धाडी रे बा वाक्य रे ताहा हमें सटीक रूपे उपस्थापन करि परिबा लिखि परिबा सेति पई किछि प्रश्न एटारे डिस्कशन करा जाउची इंपोर्टेंट प्रश्न जोडी का चैप्टर अछि सुश्रुतस्य उल्लेख कुत्र विद्यते तस्य संहिता कीदृशी रचना भवति ये गोटे प्रश्न सुश्रुत मतेन सूत्रस्य लक्षणं किम ये गोटे प्रश्न आर्षग्रंथानां विषय आधुनिकानाम् आक्षेपस्य निराकरणं कथं स्यात् कथं कः शास्त्रकर्मणि प्रधानतमः कानि विशिष्ट शास्त्र प्रकर्माणि सुश्रुतेन व्याख्यातानि किं नाम फाळपट्टळ विधानं चिकित्सा विज्ञानं विभज्य तत्र संप्रदायर्थ नामानि च लिखत सुश्रुतस्य परिचय प्रबंधानुसारं प्रदेयः सुश्रुतेन कृतानि शास्त्रज्ञस्य लक्षणानि लिखत दल्लनेन शास्त्रज्ञस्य लक्षणस्य उपरि यत् व्याख्या विहितं तद् वर्णयत आर्ष विज्ञान ग्रंथ विषय आधुनिकानां कः आक्षेप गोटे इंपोर्टेंट प्रश्न स्वस्तिक यंत्राणां मुखानि कीदृशानि स्युः का सुनम्य शस्त्रचिकित्सा या मध्य गोटे इंपोर्टेंट क्वेश्चन एवं ए विषय रो तापरे अछि उत्कल भाषा या अनुवाद किछि किछि वाक्य परीक्षा रे आसीबो जहा को हमें ओडिया रे संपूर्ण भाव रे अनुवाद रखिबा एवं तापरे आसुची दीर्घ प्रश्नोत्तराणी ए चैप्टर रो जदी देखा जाय दीर्घ प्रश्नोत्तर केउ जगह रे अछि ताहा हमें टिके आलोकपात करनवा प्रथमे सुश्रुतंकर परिचय एवं सुश्रुत संहिता कीदृशी रचना या को मिसई की सेकंड पैराग्राफ थर्ड पैराग्राफ को नै की गोटे लंकोसी नहीं परिबो तापरे शास्त्रज्ञस्य लक्षण एवं तस्य परि डल्लणस्य व्याख्या ये गोटे लंकोसी नहीं परिबो तापरे हमर यंत्र उपरे जो अछि यंत्राणि कति प्रकारकाणि 60 प्रकारकाणि प्रति यंत्र कति विधानि तस्य नामानि च तस्य निर्माण पद्धति च लिखत तेकरी एहाको यंत्राणाम उपरि सुश्रुत यंत्रशास्त्र कर्माणि इति विषय जत लिखितम तदुपरि लिखत ये गोटे लंकोसिन्न मैटर जहाँ हमर विषय आरंभ हेब सुश्रुतानां शास्त्र कर्मणि उपयोज्यानां यंत्राणां संख्या शताधिका अस्ति वस्तुतः शास्त्र कर्मणि वैद्यस्य हस्त एव प्रधानतम तद्रुते यंत्राणाम् अप्रवृत्तिरेव सर्वाणि अपि यंत्रकर्माणि तदधीनानि च ततः परं तत्र 24 स्वस्तिक यंत्राणि 2 संगंसे 2 ताळयंत्रे 20 नाडयः 28 शलाका 25 उपयंत्राणि च सन्ति तानि सर्वाणि प्राय लोह निमित्तानि तत्सदृश वस्तु निमित्तानि वा तत्र नाना प्रकाराणां मृगपक्षिणां मुखैः एतेषां यंत्राणां मुखानि प्राय सदृशानि भवन्ति तत्सारूप्य तन्निर्देशनात् केनापि चिकित्सकेन स्वजुक्त्या स्वप्रतिभया च स्वदेशानुसारम् अन्य यंत्राणाम् आविष्कारः अपि कर्तुं शक्यते तानि यंत्राणि कीदृशानि स्युः समाहितानि श्लग्नमुखानि सुदृढानि सुरूपाणि सुग्राह्यानि च स्युः एतिक रहिला परे
तापरे स्वस्तिक यंत्र उपरे जहाँ लिखाई छि स्वस्तिक यंत्राणि अष्टादश अंगुल प्रमाणानि भवेयुः तेषां मुखानि सिंह व्याघ्र वृक तरक्ष रुक्ष इत्यादयः मुखानि पशुपक्षिणां मुखानि मृगपक्षिणां मुखानि मसूराकृतिभिः किलैकैः अवबद्धानि मूले अंकुशवत् वारंगाणि च भवन्ति अस्ति लग्नस्य शल्यस्य उद्धरणार्थम् एतानि उपयुज्यन्ते। ही हमर यंत्र संबंधी उत्तरटी रहिबो दीर्घ प्रश्नोत्तर। तापर जदि देखा जाए दीर्घ प्रश्नोत्तर पई आ गोटे इंपोर्टेंट पार्ट हला काहा शस्त्रचिकित्सा जाश्च सुश्रुतेन क्रियन्ते स्म। एथिरे हमर रहिबो जे शस्त्रचिकित्सा जहाँ शस्त्रचिकित्सा पूर्वं सुश्रुतेन क्रियन्ते स्म यथा पुनर्नासांग रचना नासिकाया स्वरूपस्य परिवर्तनम् अंगास्थि विच्छेदनम् अंगानाम् अस्थिनां च शरीरात् अपसारणम् गुणमोन्मूलनं शरीरे जातानां रोगग्रन्थीनां निवारणम् अंतर्वृद्धि निवारणं बाह्य चिकित्सा केनचित् कारणेन स्वस्थानात् बहिः आगतस्य अंगस्य समीकरणं मूत्राशय उत्पन्नानाम् अस्मसदृशानां निवारणं गर्भाशयात् मूर्तगर्भस्य अपसारणं भगंधर मूल व्याधि प्रकृतीनां चिकित्सा इत्यादयः शल्यतंत्रं कंठस्य अधस्तत् स्थितिषु भागेषु उत्पन्नानां व्रणादीनां चिकित्सा शलाक्यजंत्रं कंठात् ऊर्ध्वं तन्नाम कर्णनेत्र नासिका मुखादिषु अवयवेषु उत्पन्नानां रोगाणां चिकित्सा इत्यादयः। तले एतिका हेबसे लंग क्वेश्चन आंसर एवं तापरे आउडे लंग क्वेश्चन हे परिबो का नाम सुनम्य शस्त्र चिकित्सा तस्योपरि तस्य प्रथमावस्थायाम् उपरि च लिखत तद्रे हमें लिखिवा सुनम्य शस्त्र चिकित्सा डेफिनेशन अस्ति सदृश कठिन भागं विहाय देहस्य अन्येषां मृदुल भागानां छेदनं शस्त्रेण कृत्वा ततः उद्धृत्य देहस्य अन्यस्मिन् स्थाने तेषां सुस्थापनम् एव सुनम्य शस्त्र चिकित्सा इति उच्यते। का नाम सुनम्य शस्त्र चिकित्सा आंसर तापरे तार डेरिवेशन रहिबो तापरे तार लेंदिनेस रहिबो जे उद्धृत भाग नूतन स्थाने तदंगी भूय एव तथा यथा तिष्ठेत् तथा स्थापनार्थं नितरां कौशलम् अपेक्षितं भवति। अस्याः सुनम्य शस्त्र चिकित्साया जननी भारतभूमि इति एतत् सर्वैः अंगीक्रियते एव। पुरुषस्य विशाल नितंब प्रदेशात् चर्मोद्धृत्य तेन भग्नाय नासिकाय छिन्नस्य कर्णस्य वा यथापूर्वं प्रतिष्ठापनं काचित् कला तस्यां प्राचीन भारतीयाः अतीव परिणताः आसन् एवं तार प्रथमावस्था तथा लघाजीव जे फल प्रदेश चर्म उद्धृत्य छिन्नाया नासिकाया स्थाने तस्य प्रतिष्ठापनं तु ततोपि साधारणं प्रकर्म आसीत्। एतत् प्रकर्म आधुनिक शस्त्र चिकित्सायाम् इदानीमपि उपयुज्यते फाळपट्टाळ विधान नामधेयेन। भारते 1737 तमे ख्रीष्टाब्दे एव देशीय वैद्याः एतत् प्रकर्म कुर्वन्ति स्म। तस्मिन् वर्षे जेंटलमैन्स मैगजीन नामिकायाम् आङ्ग्लपत्रिकायां तस्य चित्रमपि प्रकटितम् अभवत्। तदनन्तरं यूरोप देशेषु तद्विषये महान् प्रचारः अपि जातः। एइभଳି भाବରେ सुनम्य शस्त्र चिकित्सा एवं तार प्रथमावस्था उपरे उपयोगी दीर्घ प्रश्नर उत्तर आमे लिखिबा। तापर अछि व्याकरण आलोचना। आमे जानिछे हमर पूर्व अध्याय मानकर जतले किछि अंश गद्यांश को आलोचना कराइतला ता भितरे संपूर्ण मात्रा विषयर व्याकरणगत आलोचना करा जाइछि। यथा ए विषय आमे पाइबा परीक्षा रे संधि संधि विच्छेद सकारण व्यक्ति केतेकांशरे किछि समास को पाइबा। एठारे तुमମାନଙ୍କ गोचरार्थे किछि संधि संधि विच्छेद इत्यादि आलोचना करिबा को जिवा। उल्लेख उत्लेख इदानीम इत्यादीनाम इति आदीनाम असम्मोहश्च असम्मोहः युक्तच शब्दैश्च शब्दैः युक्तच प्राप्तानुष्ठाने प्राप्तयुक्त अनुष्ठाने व्रणच्छेदादिषु व्रणच्छेद युक्त आदिषु रक्तादि दर्शने रक्तयुक्त आदि दर्शने सूत्रणाच्चैव सूत्रणात् युक्त च युक्त एव नास्ति न युक्त अस्ति तदुपरि तत् युक्त उपरि तदधीनानि तत् युक्त अधीनानि तन्निर्देशनात् च तत् युक्त निर्देशनात् युक्त च अष्टादश अंगुल प्रमाणानि अष्टादश युक्त अंगुल प्रमाणानि एतत् निर्देशनमेव एतत् युक्त निर्देशनं युक्त एव तन्नाम तत् युक्त नाम एतच्च एतत् युक्त च अंगास्थि विच्छेदनम् अंग युक्त अस्थि विच्छेदनं भवतीति भवति युक्त इति व्रणादीनां व्रणयुक्त आदीनां सुस्थापनमेव सुस्थापनं युक्त एव
ततोपि ततः युक्तोपि चित्रमपि चित्रं युक्तोपि व्रणम् अवगाढमूलं व्रणं युक्त अवगाढमूलं नारभते न युक्त आरभते क्लमो न क्लमः युक्त न इत्यन्ये इति युक्तान्ये किमपि किं युक्तापि सुश्रुतोक्तानां सुश्रुतयुक्त उक्तानाम् अवगमनार्थम् अवगमनयुक्तार्थम् अप्रवृत्तिरेव अप्रवृत्तिः युक्त एव इत्युक्ते इति युक्त उक्तेः शल्योद्धरणं शल्ययुक्त उद्धरणम् इत्यादीनि इति युक्त आदीनि काश्चन काह युक्त चन जाश्च जाह युक्त च गुल्मोन्मूलनं गुल्मयुक्त उन्मूलनं मूत्राशय मूत्रयुक्त आशय इत्यादयः इति युक्त आदयः इत्येतत् इति युक्त एतत् तद विषय तद युक्त विषय। तापरे आमे किछि सकाण व्यक्ति को नहीं जीवा आयुर्वेदे दो संप्रदाय प्रचलित आयुर्वेदे अधिकरण सप्तमी संप्रदाय कर्तरी प्रथमा वाल्मीकि रामायण सुश्रुतस्य उल्लेख अस्ति वाल्मीकि रामायणे द्वितीयक शब्द अधिकरण सप्तमी सुश्रुतस्य संबंधे षष्ठी वा षष्ठी उल्लेखः कर्तरी प्रथमा भयभीते हि साध्यमपि प्रणम अवगाढ मूलं नारभते भयभीते अधिकरण सप्तमी व्रणं कर्मणि द्वितीया आतुरस्य चीरं क्लमो न भवति आतुरस्य संबंधे षष्ठी क्लमो कर्तरी प्रथमा चीरं व्यक्त्यर्थे द्वितीया भारतीयेषु अर्थविज्ञान ग्रंथेषु विषय प्रतिपादनम् अतीव साधारण रीत्या कृतं भवति भारतीयेषु अर्थविज्ञान ग्रंथेषु द्वितीयक शब्द अधिकरण सप्तमी विषय प्रतिपादनम् उक्ते कर्मणि प्रथमा साधारण रीत्या प्रकृत्यादिभ्यो तृतीया तत्र विषयाणां वैविध्यस्य आधिक्यात् किमपि स्पष्टं न भवति विषयाणां संबंधे षष्ठी वा षष्ठी वैविध्यस्य संबंधे षष्ठी आधिक्यात् हेतु पंचमी किम उक्ते कर्मणि प्रथमा तर्हि सुश्रुत ग्रन्थः आधुनिकैः वैज्ञानिकैः अपि श्लाघनीयो भवति सुश्रुत ग्रन्थः अत्र उक्ते कर्मणि प्रथमा आधुनिकैः वैज्ञानिकैः द्वितीयक शब्द अनुक्ते कर्तरि तृतीया बहुनि चित्राणि रचितानि सन्ति चित्राणि उक्ते कर्मणि प्रथमा सः प्रयत्नः कृतः अस्ति सः कर्तरि प्रथमा प्रयत्नः कर्मणि द्वितीया तत् ऋते यन्त्राणाम् अप्रवृत्तिरेव तत् ऋते योगे द्वितीया यन्त्राणां सम्बन्धे षष्ठी वा षष्ठी मृगपक्षिणां मुखैः एतेषां यन्त्राणां मुखानि प्राय सदृशानि भवन्ति मृगपक्षिणां सम्बन्धे षष्ठी मुखैः सहर्ते तृतीया वा सह इहपदो योगे तृतीया एतेषां यन्त्राणां सम्बन्धे षष्ठी वा षष्ठी मुखानि कर्तरि प्रथमा अन्य यन्त्राणाम् आविष्कारः अपि कर्तुं शक्यते अन्य यन्त्राणां कृतयोगे षष्ठी आविष्कारः उक्ते कर्मणि प्रथमा अस्थि लग्नस्य शल्यस्य उद्धरणार्थम् एतानि उपयुज्यन्ते अस्थि लग्नस्य शल्यस्य द्वितीयक पदः सम्बन्धे षष्ठी वा षष्ठी एतानि उक्ते कर्मणि प्रथमा एतानि सुश्रुतस्य एतानि मुखस्य चित्राणि लिखितानि सन्ति एतानि चित्राणि उक्ते कर्मणि प्रथमा मुखस्य सम्बन्धे षष्ठी वा षष्ठी अस्माभिः एतद् अवश्यं स्मर्तव्यम् अस्माभिः अनुक्ते कर्तरि तृतीया एतद् उक्ते कर्मणि प्रथमा अनेन लेखकेन प्रथमं मृगपक्षिण मुखस्य चित्राणि लिखितानि अनेन लेखकेन द्वितीयकपद अनुक्ते कर्तरि तृतीया प्रथमं क्रियाविशेषण द्वितीया मृगपक्षिणां सम्बन्धे षष्ठी वा षष्ठी मुखस्य मध्ये सम्बन्धे षष्ठी वा षष्ठी चित्राणि उक्ते कर्मणि प्रथमा एतेन सुश्रुतस्य विवरणं यथार्थरूपेण चित्रितं भवति एतेन करणे तृतीया सुश्रुतस्य सम्बन्धे षष्ठी वा षष्ठी विवरणम् उक्ते कर्मणि प्रथमा यथार्थ रूपेण प्रकृत्यादिभ्यो तृतीया एतैः शस्त्रैः संलग्नः रुग्णस्य शरीरस्य अङ्गं ग्रहीतुं शक्नोति एतैः करणे तृतीया एतैः शस्त्रैः द्वितीयकपदः संलग्नः कर्तरि प्रथमा रुग्णस्य शरीरस्य सम्बन्धे षष्ठी वा षष्ठी अङ्गं कर्मणि द्वितीया विशिष्टानि कतिपय शस्त्र प्रकर्माणि अपि सुश्रुतेन व्याख्यातानि विशिष्टानि एवं कतिपय शस्त्र प्रकर्माणि द्वितीयक उक्ते कर्मणि प्रथमा सुश्रुतेन अनुक्ते कर्तरि तृतीया एतदर्थं तेन सुनम्य शस्त्र चिकित्सा आविष्कृता अस्ति तेन अनुक्ते कर्तरि तृतीया सुनम्य शस्त्र चिकित्सा उक्ते कर्मणि प्रथमा पुरुषस्य विशालात् नितम्बप्रदेशात् चर्म उद्धृत्य तस्य अन्यत्र प्रतिष्ठापनं काचित् कला पुरुषस्य सम्बन्धे षष्ठी वा षष्ठी विशालात् एवं नितम्बप्रदेशात् द्वितीयक अपादने पंचमी चर्म कर्मणि द्वितीय तस्य कृतयोगे षष्ठी
तस्यां प्राचीन भारतीय अतीव परिणताः आसन् तस्यां परिणत पदयोगे षष्ठी प्राचीन भारतीयाः कर्तरी प्रथम परिणताः मध्य कर्तरी प्रथम एभଳି ଆହୁରି ଅନେକ ସକାଳେ ବ୍ୟକ୍ତି ପ୍ରତି ଧାଡ଼ିରୁ ହିଁ ନିର୍ଣ୍ଣୟ ହୋଇପାରିବ। ତା ଛଡ଼ା କିଛି ସମାସର ଆଲୋଚନା କରିବା। ଆର୍ଷ ଗ୍ରନ୍ଥୁ କର୍ମଧାର ସମାସ ଚିକିତ୍ସା ବିଜ୍ଞାନେ ମଧ୍ୟପଦଲୋପୀ କର୍ମଧାର ସମାସ अप्रवृत्ति न्यायतत्पुरुष समास शस्त्रकर्मणि कर्मधार समास अर्थगर्भितम तृतीय तत्पुरुष समास शताधिका पंचमी तत्पुरुष समास लौह निमित्तानि तृतीय तत्पुरुष समास स्वप्रतिभया षष्ठी तत्पुरुष वा कर्मधारे शल्योद्धरण षष्ठी तत्पुरुष यथापूर्वम अव्ययभाव समास स्थापनार्थम नित्य समास आधुनिक ग्रंथेषु कर्मधार समास इत्यादयः अर्थात एइभଳି ଭାବରେ ଆହୁରି ଅନେକ ସମାସ ଉପଯୋଗୀ ଶବ୍ଦ ପରୀକ୍ଷାରେ ପାଠ ଭିତରୁ ଆସିବ। ଯଦିଚ ସମାସ ଗାଇଡଲାଇନ୍ କହୁଛି ନନ୍ ଟେକ୍ସଟ ଗ୍ରାମାରରୁ ଆସିବ, କିନ୍ତୁ ତାର ତ ଉଦାହରଣ କିଛି ବିଷୟ ଭିତରେ ନିଶ୍ଚିତ ଭାବରେ ବ୍ୟବହୃତ ହୋଇଥିବ, ଯେଭଳି କି ଯଥା ପୂର୍ବଂ ଯଥାଶକ୍ତି ଇତ୍ୟାଦୟ। ତାହେଲେ ଏଇ ପରୀକ୍ଷା ଉପଯୋଗୀ ପ୍ରଶ୍ନୋତ୍ତର ଆଲୋଚନା ତୁମମାନଙ୍କ ପାଇଁ उपयोगी होइथिले। निश्चित भाव में तुम मैंने चैनल को लाइक सब्सक्राइब और शेयर कर उत्साहित करियो बोली मोर आशा और विश्वास। धन्यवाद।